इदानीम् आदेशः आ इति आदेशः अस्ति किल अत्र पाणिनी वदति एकादेशः इति द्वयोः स्थाने एकः वर्णः आगच्छति चेत् तस्य नाम एकादेशः एकस्य वर्णस्य स्थाने अन्यः वर्णः आगच्छति तदा आदेशः इदानीम् अ अ द्वयोः स्थाने अ आगच्छति दे इव् अनन्तरं किमस्ति आ आ इति योजनं कुर्मः अनन्तरं लयः दे इव् आ लयः देवालयः देव आलयः देवालयः इदानीं विद्या आलयः प्रथमपदस्य अन्तिमाक्षरं किमस्ति आ इति अस्ति द्वितीयपदस्य आरम्भाक्षरम् आ इदानीम् आ आ द्वयोपि सवर्णाक्षरं सवर्णः एव किल अतः द्वयोः सवर्णयोः योगे आ प्लस् आ यदा योजयति किमागच्छति दीर्घः नाम तस्य वर्णस्य दीर्घः आ यदा योजयामः वदामः योजयित्वा वदामः विद्यालयः विद्या आलयः विद्यालयः अतः सवर्णयोः द्वयोः वर्णयोः योगे तस्य वर्णस्य दीर्घः आगच्छति तदा तस्य सन्धेः नाम सवर्णदीर्घसन्धिः सवर्णदीर्घसन्धिः इदानीं दृष्टवन्तः एवमेव इ ई उ ऋ यदा योजयति तत्र तस्य वर्णस्य दीर्घः भवति दीर्घाक्षरम् आगच्छति तदेव सवर्णदीर्घसन्धि अत्र संशयः अस्ति वा तद् प्रयत्नः इति अस्ति किन्तु आरम्भे एतद् अस्ति चेत् पर्याप्तं स्थानं पश्यामः चेत् किञ्चित् सरलं भवति अतः एकादेशः आदेशः एकादेशः अस्ति इदानीं एकम् अक्षरमस्ति एकस्य अक्षरस्य स्थाने अन्य अक्षरम् आगच्छति तद् आदेशः इदानीम् अक्षरद्वयमस्ति पूर्वम् एकमस्ति परम् एकम् अक्षरमस्ति द्वयोः योगे एकमेव अक्षरम् आगच्छति अक्षरद्वयम् अस्ति तत्स्थाने एकम् अक्षरम् आगच्छति एकादेशः इति इदानीं तत्र देव अस्ति आलयः आ अस्ति द्वयोः स्थाने आगच्छति अतः एकादेशः आदेशविषये अग्रे आगच्छामि एकादेशः नाम इदानीं देव इति पूर्वपदम् इति वदामः आलयः इति अस्ति किल तद् पदम् उत्तरपदं पूर्वं परम् इति वदामः पूर्व अथवा उत्तर इति पूर्वपदस्य एकमक्षरम् पूर्वपदस्य अन्तिमाक्षरम् अनन्तरम् उत्तरपदस्य आदिमम् अक्षरं द्वयमेव वयं योजयामः किल तदा किं भवति द्विविधं भवति आदेशः द्वयोः पूर्वप्रथमपदस्य नाम पूर्वपदस्य अन्तिमाक्षरम् उत्तरपदस्य आदिमाक्षरं द्वयं यदा योजयामः द्वयोः स्थाने एकमेव अक्षरम् आदेशरूपेण आगच्छति एकादेशः नो चेत् पूर्वपदस्य स्थाने अन्यः वर्णः आगच्छति पूर्वपदस्य अन्तिमाक्षरस्य स्थाने अन्तिमवर्णस्य स्थाने अन्यः वर्णः आगच्छति चेत् आदेशः आदेशः नाम एकस्य वर्णस्य एव अन्यवर्णः आगच्छति इत्यर्थः एकादेशः नाम पूर्वपरयोः स्थाने आदेशः आगच्छति अतः सवर्णदीर्घसन्धिः आदेशसन्धिः वा एकादेशसन्धिः वा एकादेशसन्धिः इदानीम् एकं दृष्टम् अग्रिम अस्ति गुणसन्धिः गुणसन्धिः इदानीं गुण इति पदं प्रसिद्धं पदमस्ति
भगवद्गीतायामपि वयं पठामः किल गुणत्रयविभागयोगः इत्यपि अस्ति तत्र सः गुणः वा. अनन्तरं रामायणे नारदः वाल्मीकिः नारदं पृच्छति अस्मिन् लोके कः गुणवान् इति पृच्छति. तर्हि सः गुण इति अर्थः सः अर्थः वा इति चेत् न. शास्त्रदृष्ट्या अन् अर्थः भिन्नः. पाणिनी वदति अदेङ् गुणः इति. अत् एङ् अत् नाम अ इति ह्रस्वाक्षरं. एङ् नाम कुत्र आगच्छति? माहेश्वरसूत्रे कुत्र आगच्छति एङ् इति? ए ओङ् अस्ति वा? तर्हि अक्षरद्वयं स्वीकुर्मः वा? ए ओ इति. अतः पाणिनीभाषया यदा पश्यामः गुणः इत्युक्ते ए ओ. एतत् त्रयं किं? गुणाक्षरं. तर्हि गुणसन्धिः नाम यदा द्वयोः वर्णयोः योगे तत्र किम् आगच्छति? गुणः आगच्छति नाम गुणवर्णः आगच्छति. सवर्णदीर्घः इति उक्तवन्तः किल, नाम दीर्घः एव आगच्छति. अत्र गुणाक्षराणि आगच्छन्ति द्वयोः वर्णयोः योगे, द्वयोः अक्षरयोः योगे गुणाक्षरम् आगच्छति इति चेत् गुणसन्धिः. नाम गुणाक्षरं नाम किम्? ए ओ. एतत् त्रयं पाणिनी किम् इति वदति? गुणः इति वदति. यद्यपि त्रयमस्ति त्रिगुणम् इति तत्र यद् वयं वदामः तद् न, पाणिनीदृष्ट्या एतानि अक्षराणि त्रीणि अक्षराणि एव गुणः इति संज्ञया सः प्रयोगं करोति. अतः ए ओ एतत् त्रयम्. इदानीं ए आ ए ओ आगच्छति कदा आगच्छति? नियमः कः? कस्मिन् सन्दर्भे कयोः द्वयोः वर्णयोः योगे गुणः आगच्छति इति अस्माकं मनसि संशयः आगच्छति. इदानीं पूर्वपदस्य अन्तिमाक्षरम् अस्ति, पूर्वपदस्य अन्तिमाक्षरमस्ति, अनन्तरम् उत्तरपदस्य आदिमाक्षरमस्ति. पूर्वपदस्य अन्तिमाक्षरम् अ अथवा आ? अथवा आ. उत्तरपदस्य आदिमाक्षरम् इ अथवा इ अस्ति इति चिन्तयतु. इ अथवा इ. पूर्वपदस्य अन्तिमाक्षरं किम्? अ अस्ति अथवा तस्य दीर्घम् आ अस्ति. उत्तरपदस्य आदिमाक्षरं किमस्ति? इ अथवा तस्य दीर्घाक्षरम् इ अस्ति. द्वयोर्योगे अकार इकारयोर्योगे आकार ईकारयोर्योगे अक्षरद्वयो वर्णद्वयोः वर्णद्वयस्य योगे किं भवति इति चेत् ये इति आदेशः आगच्छति. ये इति आदेशः अस्ति, एकादेशः अस्ति. एकादेशः अस्ति. एकादेशः नाम द्वयोः स्थाने ये इति आगच्छति. द्वयोः स्थाने एकमक्षरमेव आगच्छति किल. इदानीम् अकार इकारयोर्योगे एकारः. एकम् उदाहरणं वदामि, तदा सरलं भवति. देव इन्द्रः. इदानीं किं करणीयं? पूर्वपदस्य अन्तिमाक्षरं किम्? उत्तरपदस्य आदिमाक्षरं किम्? इ. अकार इकारयोर्योगे किं भवति? ए आगच्छति. दे इव् ये देवे इन्द्रः देवेन्द्रः देव इन्द्रः देवेन्द्रः. कथं तस्य परिवर्तनं?
ಪೂರ್ವಪದಸ್ಯ ಅಂತಿಮಾಕ್ಷರಂ ಅಕಾರಃ, ಉತ್ತರ ಪದಸ್ಯ ಆದಿಮಾಕ್ಷರಂ ಇಕಾರಃ, ದ್ವಯೋರ್ಯೋಗೇ ಅಕಾರ ಇಕಾರಯೋರ್ಯೋಗೇ ಗುಣಾಕ್ಷರಂ ಆಗಚ್ಚತಿ, ನಾಮ ಏ ಇದು ಆಗಚ್ಚತಿ, ಏ ಇದು ಅಕ್ಷರಂ ಆಗಚ್ಚತಿ. ಅತಃ ದೇವ ಇಂದ್ರ ದೇವೇಂದ್ರ ದೇವ ಇಂದ್ರ ಧನಿ ಆ ಸ್ಥಾನೇ ಯೇ ಆಗಚ್ಚತಿ ವಾ, ಈ ಸ್ಥಾನೇ ಯೇ ಆಗಚ್ಚತಿ ವಾ, ದ್ವಯೋಃ ಸ್ಥಾನೇ ಆಗಚ್ಚತಿ. ಅತಃ ಗುಣಸಂಧಿ ಏಕಾದೇಶ ಸಂಧಿ ಅಕಾರ ಇಕಾರಯೋರ್ ಯೋಗೇ ಏಕಾರ ಏಕಾದೇಶ ಸ್ಯಾತ್. ಅಕಾರ ಇಕಾರಯೋರ್ ಯೋಗೇ ಗುಣ ನಾಮ ಅತ್ರ ಗುಣಾಕ್ಷರ ಏ ಏಕಾದೇಶ ಭವತಿ. ಅತಃ ಗುಣಸಂಧಿ ಏಕಾದೇಶ ಸಂಧಿ, ಸವರ್ಣ ದೀರ್ಘ ಸಂಧಿ ಏಕಾದೇಶ ಸಂಧಿ, ಗುಣಸಂಧಿ ಏಕಾದೇಶ ಸಂಧಿ. ದೇವ ಇಂದ್ರ ಇದನ್ನ ಮಹಾ ಇಂದ್ರ ಮಹೇಂದ್ರ ಮಹಾ ಇಂದ್ರ ಮಹೇಂದ್ರ ಪರಮ ಈಶ್ವರ ಪರಮೇಶ್ವರ ಮಹಾ ಈಶ ಮಹೇಶ ಏತಾನಿ ಪದಾನಿ ವಯಂ ಜಾನೀಮಃ ಪ್ರಯೋಗಂ ಕುರ್ಮಃ ಕಿಂತು ತತ್ರ ಸಂಧಿ ಕಃ ಇದಿ ತಸ್ಯ ಅಧಿಕ ವಿಚಾರಃ ನಾಸೀತ್. ಕಾರಣ ಪದ ಪ್ರಯೋಗೇ ಏವ ಅಸ್ಮಾಕಂ ವಿಚಾರಃ ಆಸೀತ್. ಇದಾನೀಂ ಇತಃ ಪರಂ ಸಂಧಿಂ ಜ್ಞಾತ್ವಾ ಯದಾ ಪದಂ ಆಗಚ್ಚತಿ ತತ್ರ ಕಃ ಸಂಧಿ ಅಸ್ತಿ ಇದಿ ಕಿಂಚಿತ್ ವಿಚಾರಣಂ ಕುರ್ಮಃ ಇತೋಪಿ ಸರಳಂ. ಅತಃ ಇದಾನೀಂ ಸವರ್ಣದೀರ್ಘಸಂಧಿ ಗುಣಸಂಧಿ ದ್ವಯಮಪಿ ಏಕಾದೇಶ ಸಂಧಿ ಏಕಾದೇಶ ಸಂಧಿ. ಗುಣಸಂಧಿ ಗುಣಸಂಧಿ ಅಸ್ತಿ ತತ್ರ ಕಿಂ ಉದಾಹರಣಮಸ್ತಿ ದೇವೇಂದ್ರ ತತ್ರ ನಿಯಮ ಪ್ರಥಮ ಪೇಟಿಕಾ ಅಸ್ತಿ ಇಲ್ಲ ತತ್ ಕಿಂ ಸೂಚಯತಿ ಪೂರ್ವಪದಸ್ಯ ಅಂತಿಮಾಕ್ಷರ ದ್ವಿತೀಯ ಪೇಟಿಕಾ ಕಿಂ ಸೂಚಯತಿ ಉತ್ತರಪದಸ್ಯ ಇಲ್ಲ ಯದಾ ಅಕಾರಂ ಹ್ರಸ್ವಂ ವಾ ಬಹುದು ದೀರ್ಘಂ ವಾ ಬಹುದು ಇಕಾರಂ ಹ್ರಸ್ವಂ ವಾ ಬಹುದು ದೀರ್ಘಂ ವಾ ಬಹುದು ಮಹಾ ಈಶಃ ಈ ದೀರ್ಘಮಸ್ತಿ ದೇವ ಇಂದ್ರ ಹ್ರಸ್ವಮಸ್ತಿ ಅತಃ ಹ್ರಸ್ವಾಕ್ಷರಂ ಅಕಾರಂ ಅಥವಾ ದೀರ್ಘಾಕ್ಷರಂ ಅಕಾರಂ ಅನಂತರಂ ಉತ್ತರಪದಸ್ಯ ಆದಿಮಾಕ್ಷರಂ ಹ್ರಸ್ವ ಇಕಾರಃ ಅಥವಾ ದೀರ್ಘ ಇಕಾರ ಯೋಗೇ ಕಿಂ ಭವತಿ ಯೇ ಇದಿ ಗುಣಾಕ್ಷರಂ ಗುಣಸಂಧಿ ನಾಮ ಗುಣಾಕ್ಷರಂ ಆಗಚ್ಚತಿ ಏವಮೇವ ದ್ವಿತೀಯಂ ಪಶ್ಯತು ಅ ಅನಂತರ ಮಾ ಅನಂತರ ಉಕಾರ ಅಸ್ತಿ ಹ್ರಸ್ವ ಉಕಾರ ಅಥವಾ ದೀರ್ಘ ಉಕಾರ ದ್ವಯೋರ್ಯೋಗೇ ಕಿಂ ಆಗಚ್ಚತಿ ಓಕಾರ ಭವತಿ ಏವೋಂ ಕಿಲ ಏವೋ ದ್ವಯಮಪಿ ಗುಣಾಕ್ಷರಮೇವ ಅತಃ ಅಕಾರ ಅನಂತರಂ ಇಕಾರ ಭವತಿ ಚೇತ್ ಏಕಾರ ಅಕಾರ ಅನಂತರಂ ಉಕಾರ ಅಸ್ತಿ ಚೇತ್ ಓಕಾರ ಓಕಾರ ಭವತಿ ತ್ವಯಾ ಉಕ್ತಂ ಇದೆ ವದ ತ್ವಯಾ ಉಕ್ತಂ ಪೂರ್ವಪದಸ್ಯ ಅಂತಿಮಾಕ್ಷರ ಉತ್ತರಪದಸ್ಯ ಆದಿಮಾಕ್ಷರ ಅಕಾರ ಉಕಾರಯೋರ್ ಯೋಗೇ ಓಕಾರ ಗುಣ ಗುಣ ಇಲ್ಲ ಗುಣಾಕ್ಷರ ಅಸ್ತಿ ಏಕಾದೇಶ ಏಕಾದೇಶ ಅಸ್ತಿ ಅತಃ ತ್ವಯೋಕ್ತಂ ತ್ವಯಾ ಉಕ್ತಂ ತ್ವಯೋಕ್ತಂ ಮಯಾ ಉಕ್ತಂ ಮಯೋಕ್ತಂ ಉದಾಹರಣ ಮಯಾ ಉಕ್ತಂ ಮಯೋಕ್ತಂ ಇದಾನಿ ತೃತೀಯಮಸ್ತಿ ಋ ಈ ಊ ಋ ಋ ಆಗಚ್ಚತಿ ಚೇತ್ ಋ ಸ್ಥಾನೆ ಇರ್
किन्तु इर् प्रसक्तिः आगच्छति तद् पूर्वम् आ अपि अस्ति अर् इति आगच्छति इर् यदा भवति तत्र अर् अकारपूर्वम् आगच्छति अतः ऋ भवति चेत् गुणाक्षरं किम् अ अनन्तरम् इर् अर् इति भवति ऋ ह्रस्वं वा दीर्घं वा भवतु तत्र अर् इति भवति मह महा प्लस् ऋषिः महा ऋषिः महाल अस्ति अनन्तरं ऋ अस्ति किल द्वयोः योगे अर् एकादेशः अतः महर्षिः सप्त ऋषिः सप्तर्षिः देवऋषिः देवर्षिः एवं तत्र गुणः एकादेशः स्यात् गुणः नाम गुणाक्षरम् एकादेशः पूर्व उत्तरद्वयोर्योगे द्वयोः स्थाने एकमेव अक्षरः अतः एवं गुणसन्धेः विशेषः इदानीम् उदाहरणं पश्यतु सुर इन्द्रः सुरेन्द्रः सुर इन्द्रः सुरेन्द्रः तथा उक्तं तथा उक्तं तथोक्तं सम्यक् अनन्तरं महा ईश्वरः महेश्वरः सूर्य उदयः सूर्योदयः चन्द्र उदयः फल उदयः फलोदयः महर्षिः महर्षिः त्यक्त्वा उत्तिष्ठ काको लूकः लूकौ काक उलूकौ काक उलूकौ सप्त ऋषिः सप्तर्षिः पठित्वेमं पठित्वा इमं पठित्वा इमं छेदं च इदं छेदम् एवं द्वित्राणि उदाहरणम् इदानीं स्पष्टमस्ति गुणसन्धिं गुणसन्धिपरिचयः भूत्वा अल् तत्र अल् अपि भवतु प्रयोग अकारः अत् अत् किल यदा ऋकारं भवति तत्र अग्रिमम् इदानीं वृद्धिसन्धिः वृद्धिसन्धिः पूर्वं किं पठितवन्तः गुणसन्धिं पठितवन्तः वृद्धिः नाम इतोपि अधिकं भवति किल ये अस्ति अनन्तरं किम् आगच्छति ऐ वो अस्ति ततोपि औ इति आगच्छति अक्षरभेदः एव गुणाक्षरं यदा भवति तस्य वृद्धिः तस्य वृद्धिः नाम दीर्घाक्षरं किम् अनन्तरं ये अस्ति तत्र ऐ इति भवति वृद्ध्यक्षरं वो अस्ति गुणे वृद्धिमध्ये औ भवति ओ ऐ औ वृद्ध्यक्षरम् एतत् त्रयं वृद्ध्यक्षरम् इति वदामि वृद्ध्यक्षरं किम् आ ऐ औ एतत् त्रयं वृद्ध्यक्षरम् इति पाणिनिप्रयोगं करोति वृद्धिसन्धिः नाम यत्र वृद्ध्यक्षराणि आगच्छन्ति तत्र वृद्धिसन्धिः अस्ति इति वदति इदानीं कदा वृद्धिसन्धिः भवति कः सन्दर्भः पूर्वपदस्य अन्तिमाक्षरं किं स्यात् इति विचारं कुर्मः अत्रापि यथा गुणसन्धिमध्ये पूर्वपदस्य अन्तिमाक्षरं किम् इति उक्तवन्तः
अथवा आ अत्रापि समान पूर्वपदस्य अन्तिमाक्षरम् अ अथवा आ अस्ति उत्तरपदे गुणसन्धि मध्ये ई ऊर् दृष्टवन्तः अत्र किं भवति इति चेत् प्रथमं ए अथवा ऐ ए अस्ति अथवा ऐ अस्ति तदा ऐ इति वृद्धिसन्धिः वृद्धिसन्धिः भवति एक एकम् एक अस्ति वा एकम् ए अस्ति वा उत्तरपदस्य आदिमम् अक्षरम् अतः अकार एकारयोः युगे ऐकारः एकादेशः स्यात् तत्रापि एकादेशः यथा गुणसन्धिमध्ये एकादेशः तथा वृद्धिसन्धिमध्येपि एकादेशः एकादेशसन्धिः सवर्णदीर्घसन्धिं पठितवन्तः तत्र एकादेशसन्धिः नाम पूर्ववरयोः एकमेव अक्षरम् आदेशरूपेण आगच्छति एवमेव गुणसन्धिः अपि एकादेशसन्धिः इदानीं वृद्धिसन्धिः अस्ति तत्रापि एकादेशः नाम अनन्तरं ए च एव चैव इति आगच्छति च मध्ये अ अस्ति अन्तिमाक्षरम् अ अनन्तरं एव मध्ये आदिमाक्षरम् ए अकार एकारयोर्योगे ऐकारः एकादेशः स्यात् अतः चैव तथा एव तथैव अतः अत्र एक एकम् एकैकम् अष्ट ऐश्वर्यम् अष्टैश्वर्यम् अतः आदिमाक्षरं नाम पूर्वपदस्य अन्तिमाक्षरम् अ अथवा आ उत्तरपदस्य आदिमाक्षरम् ए अस्ति अथवा ऐ अस्ति किन्तु वृद्ध्यक्षरम् ऐ आगच्छति अष्ट ऐश्वर्यम् अष्ट अस्ति ऐश्वर्यम् ऐ अस्ति योगे ऐ एव अष्टैश्वर्यम् अष्टैश्वर्यम् इति आगच्छति द्वितीयमस्ति अ अथवा आ वो अथवा औ ओकारः अथवा औकारः द्वयोर्योगे औकारः एकादेशः स्यात् औकारः एकादेशः स्यात् अतः इदानीमेकम् उदाहरणं मम औषधं मम अस्ति औषधम् औ अतः अकार औकारयो योगे औकारः वृद्धिसन्धि अतः औकारः एकादेशः स्यात् अतः मम औषधम् महा औषधं महौषधं महा औषधं महौषधम् अनन्तरं यदा ऋ आगच्छति पूर्वं गुणसन्धिमध्ये दृष्टवन्तः अर् अत्र आर् अत्र कारणम् आ एव वृद्धिसन्धि वृद्ध्यक्षरं किल अतः आर् इति भवति अतः उप अनन्तरं ऋच्छति तत्र उपार्च्छति उपऋच्छति उपार्च्छति अत्र सामान्यं क्रियापदेन क्रियापदम् उपसर्गः द्वयोर्सम्बन्धः भवति यदा ऋकारः आगच्छति तत्र पृच्छति इति क्रियापदमस्ति उप इति उपसर्गः अस्ति उपसर्गसहितं यदा पृच्छति इति क्रियापदं भवति तत्र किमागच्छति कारणम् अ अस्ति ऋ अस्ति गुणसन्धिः अपि आगच्छति किल इति संशयः आगच्छति किल तदर्थमेव विशेषविधिः अस्ति अकारः अस्ति ऋच्छति ऋ इति आदिमाक्षरमस्ति क्रियापदस्य आदिमाक्षरमस्ति तर्हि तत्र गुणसन्धिः नागच्छति वृद्धिसन्धिः आगच्छति अतः अत्र तत्र पूर्वं दृष्टवन्तः गुणसन्धिमध्ये सप्त ऋषिः दृष्टवन्तः तत्र नामपदमेव अस्ति
तु अत्र क्रियापदं वृत्तिसन्धिमध्ये क्रियापदं भवति तदेव किञ्चित् भेदः भवति अतः उपऋच्छति उपार्च्छति वृत्तिसन्धिः चेत् वृत्त्यक्षरम् आ हृस्थाने युर् अतः आर्च्छति उपार्च्छति इति वृत्तिसन्धिः सवर्णदीर्घसन्धिः एकादेशसन्धिः गुणसन्धिः एकादेशसन्धिः वृद्धिसन्धिः एकादेशसन्धिः एकादेशसन्धिविषये सन्धित्रयं पठितवन्तः किं किं सवर्णदीर्घसन्धिः गुणसन्धिः वृद्धिसन्धिः अत्र स्पष्टं वा अग्रिमं गच्छामः वा गच्छति नाम गच्छति इदानीम् उदाहरणानि सन्ति एकवारं भिन्नभिन्न दातु तावदेव याति तदपि गच्छति एव ममौ ममौ वो भवतु अथवा औ भवतु औ च एतत् च एतत् तव एव तमैव देव ऐश्वर्यं देवैश्वर्यं दिव्य औषधं दिव्यौषधं रक्ता ओषधी रक्तौ औ रक्तौषधी सम्यक् पदविभागं परम औचित्यं परम औचित्यं परमौचित्यं तत्र एकदा सम्यक् राष्ट्र ऐक्यं राष्ट्रैक्यं कृष्ण औत्कण्ठ्यं कृष्णौत्कण्ठ्यं मैवं मा एवं मम एवं न ममैवं भवति मम एवं भवति तदा ममैवं किन्तु अत्र किमस्ति मैवं मा एवं मा एवं कुरु इति वदामः एवं मा कुरु इत्यर्थः मा एवं मैवं इदानीं किञ्चित् मात्रेण स्वरसन् सवर्णदीर्घसन्धि गुणसन्धि वृत्तिसन्धिविषये ज्ञातवान् किल अस्तु इदानीं यण् सन्धिः यण् सन्धिः अत्र यण् इति अस्ति किल यण् इति अस्ति तत् किम् इति चेत् प्रत्याहारः अस्ति यण् इति प्रत्याहारः प्रत्याहारः अस्ति कुत्र आगच्छति यकारः माहेश्वरसूत्रे कस्मिन् सूत्रे आगच्छति हयवर्रट् तत्र हा गच्छतु या अस्ति ततः आरभ्य इण् इति कुत्र आगच्छति लण् अतः कानि अक्षराणि भवन्ति यण् इति चेत् य व र ल अक्षरचतुष्टयं यण् इति चेत् हयवरट् इति सूत्रं लण् इति सूत्रद्वयमेव किन्तु य इति एव आरम्भः अथवा अकारः नियोजनीयः यकारात् नकारपर्यन्तं लकारपर्यन्तं अक्षरचतुष्टयं य व र ल सामान्यं माहेश्वरसूत्रे हयवरट् लण् यमगणं सर्वत्र वयम् अकारसहितं वदामः उच्चारणं कुर्मः इह् इर् इट् इत्येव वक्तव्यं किन्तु उच्चारणसौकर्यार्थं हकारादिषु अकारः उच्चारणार्थः नाम प्रयोगसमये ह इति न स्वीकरणीयम् इह् इत्येव स्वीकरणीयं या इति न स्वीकरणम् इ इत्येव स्वीकरणीयम् अतः किन्तु किमर्थं तत्र माहेश्वरसूत्रे एवमस्ति इति चेत् उच्चारणार्थः नो चेत् पठनमेव कष्टं भवति किल
तस्य उच्चारणमेव कष्टं भवति. अतः पठनसौकर्यार्थम् उच्चारणसौकर्यार्थं तत्र अकारः योजितः अस्ति. नाम यदा वयं यण् इति वदामः तत्र यावाराला इति अस्ति, प्रयोगसमये कथं स्वीकुर्मः, अकारं निष्कास्य स्वीकुर्मः. या अस्ति, रा अस्ति,